अथ गणपति अथर्वशीर्ष ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं मां अव वक्तारं अव श्रोतारं अव दातारं अव धातारं अव अनुचानवमशिष्यं अव पश्चातात् अव पुरस्तात् अव उत्तरातात् अव दक्षिणातात् अव चोद्वार्तात् अव धरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थिति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं तै प्रत्येति त्वं भूमिरापो नलो नीलौ नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भू भुवस्वरं गणादिपूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदां च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्टयादौ प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वरः। ओम नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं मां अव वक्तारं अव श्रोतारं अव दातारं अव धातारं अव अनुचानवमशिष्यं अव पश्चातात् अव पुरस्तात् अव उत्तरातात् अव दक्षिणातात् अव चोद्वार्तात् अव धरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थिति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं तै प्रत्येति त्वं भूमिरा पो नलो नीलौ नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भू भुवस्वरं गणादिपूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत् तव मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदां च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्टयादौ प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वरः। ओम नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं मां अव वक्तारं
अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थितिति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं तै प्रत्येति त्वं भूमिरापो नलो नीलौ नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चंद्रमास्त्वं ब्रह्म भू भ्रुवस्वरोम् गणादि पूर्वमुच्चारम् वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितम् तारेण रुद्धम् एतत्व मनुष्यरूपम् गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार शान्तरूपम् बिन्दुरूतररूपम् नादसन्धानम् संहिता सन्धि शेषा गणेश विद्या गणक रुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदांच वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्टयादौ प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओम नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थितिति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं तै प्रत्येति त्वं भूमिरापो नलो नीलौ नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चंद्रमास्त्वं ब्रह्म भू भ्रुवस्वरोम् गणादि पूर्वमुच्चारम् वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितम् तारेण रुद्धम् एतत्व मनुष्यरूपम् गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार शान्तरूपम् बिन्दुरूतररूपम् नादसन्धानम् संहिता सन्धि शेषा गणेश विद्या गणक रुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदांच वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्टयादौ प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओम नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थितिः सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं
तम तै प्रत्येति त्वं भूमिरापो नलौ नीलौ नभा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भू भ्रुवस्वरोम् गणादि पूर्वमुच्चारम् वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितम् तारेण रुद्धम् एतत्व मनुष्यरूपम् गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार शान्तरूपम् बिन्दुरूतररूपम् नादसन्धानम् संहिता सन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणं रदांच वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्टयादो प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिनावर। ओं नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थिति सर्वजगदिदं तैलयमेष्वति जगदिदं तै प्रत्येति त्वं भूमिरापो नलौ नीलौ नभा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भू भ्रुवस्वरोम् गणादि पूर्वमुच्चारम् वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहिता सन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणं रदांच वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्टयादो प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिनावर। ओं नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थिति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं तै प्रत्येति त्वं भूमिरा पो नलौ नीलौ नभा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भू भ्रुवस्वरोम् गणादि पूर्वमुच्चारम् वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुल
विकसितं तारेण रुद्धं एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहिता सन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितम् आविर्भूतं च सुष्ट यादव प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओं नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोध्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थितिस्थति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं तै प्रत्येति। त्वं भूमिरापो नलो नीलौ नभा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भूपूर्वस्वरं गणादिपूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धं एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहिता सन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितम् आविर्भूतं च सुष्ट यादव प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओं नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोध्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थितिस्थति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं तै प्रत्येति। त्वं भूमिरापो नलो नीलौ नभा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भूपूर्वस्वरं गणादिपूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धं एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहिता सन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं
ध्वजम् रक्तम् लंबोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगंधानुलिप्तांगम् रक्तपुष्पैषु पूजितम् भक्तानुकम्पितम् देवम् जगत्कारणमर्चितम् आविर्भूतम् च सृष्टयादौ प्रकृते पुरुषात्पर एवम् ध्यायति यो नित्यम् स योगी योगिनावर। ओम नमो व्रातपते, नमो गणपते, नमो प्रमथपते, नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोध्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममय, स्वं चिन्मयः, त्वं आनन्दमय, स्वं ब्रह्ममय, त्वं सच्चिदानन्दादितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वो जायते, सर्वजगदिदं तत्त्वस्थिति, सर्वजगदिदं तैलयमेष्वति, सर्वजगदिदं तै प्रत्येति। त्वं भूमिरा पो नलौ नीलौ नभा, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं स्थायत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्योऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा, त्वं विष्णु, त्वं रुद्र, त्वं इन्द्र, त्वं अग्नि, त्वं वायु, त्वं सूर्य, त्वं चन्द्रमास्त्वं ब्रह्म भूभुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादितदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहितासन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता। ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदाञ्च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैषु पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितं आविर्भूतं च सृष्टयादौ प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिनावर। ओं नमो व्रातपते, नमो गणपते, नमो प्रमथपते, नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। ओं नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोध्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममय, स्वं चिन्मयः, त्वं आनन्दमय, स्वं ब्रह्ममय, त्वं सच्चिदानन्दादितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वो जायते, सर्वजगदिदं तत्त्वस्थिति, सर्वजगदिदं तैलयमेष्वति, सर्वजगदिदं तै प्रत्येति। त्वं भूमिरा पो नलौ नीलौ नभा, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं स्थायत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्योऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा, त्वं विष्णु, त्वं रुद्र, त्वं इन्द्र, त्वं अग्नि, त्वं वायु, त्वं सूर्य, त्वं चन्द्रमास्त्वं ब्रह्म भूभुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादितदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहितासन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता। ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदाञ्च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तांगं रक्तपुष्पैषु पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितं आविर्भूतं च सृष्टयादौ प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिनावर। ओं नमो व्रातपते, नमो गणपते, नमो प्रमथपते, नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। ओं नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव
त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि, सत्यं वच्मि, अव त्वं माम् अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानुचानवमशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवउत्तरात्तात्, अवदक्षिणात्तात्, अवचोद्वार्तात्, अवधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्, त्वं वाग्ममयस्त्वं चिन्मयः, त्वं आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दादितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं तत्त्वो जायते, सर्वजगदिदं तत्त्वस्थितिस्थति, सर्वजगदिदं तैलयमेष्वति, जगदिदं तै प्रत्येति, त्वं भूमिरापो नलो निलौ नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं स्थायत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्योऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो दायन्ति नित्यं, त्वं ब्रह्मा, त्वं विष्णु, त्वं रुद्र, त्वं इन्द्र, त्वं अग्नि, त्वं वायु, त्वं सूर्य, त्वं चन्द्रमास्त्वं ब्रह्म भूभुवस्वरं गणादिपूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वारशान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहितासन्धि शेषा गणेशविद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितम् आविर्भूतं च सुष्टयादौ प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओम नमो व्रातपते, नमो गणपते, नमो प्रमथपते, नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि, सत्यं वच्मि, अव त्वं मां अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानुचानवमशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवउत्तरात्तात्, अवदक्षिणात्तात्, अवचोद्वार्तात्, अवधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्, त्वं वाग्ममयस्त्वं चिन्मयः, त्वं आनन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दादितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वजगदिदं तत्त्वो जायते, सर्वजगदिदं तत्त्वस्थितिस्थति, सर्वजगदिदं तैलयमेष्वति, जगदिदं तै प्रत्येति, त्वं भूमिरापो नलो निलौ नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं स्थायत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्योऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो दायन्ति नित्यं, त्वं ब्रह्मा, त्वं विष्णु, त्वं रुद्र, त्वं इन्द्र, त्वं अग्नि, त्वं वायु, त्वं सूर्य, त्वं चन्द्रमास्त्वं ब्रह्म भूभुवस्वरं गणादिपूर्वमुच्चारं वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वारशान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहितासन्धि शेषा गणेशविद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणीं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितम् आविर्भूतं च सुष्टयादौ प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओम नमो व्रातपते, नमो गणपते, नमो प्रमथपते, नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि, सत्यं वच्मि, अव त्वं माम् अववक्तारम्,
अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वारतात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थिति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं तै प्रत्येति त्वं भूमिरापो नलो नीलौ नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्म त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भूभुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्व मनुष्यरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहितासन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणं रदाञ्च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितम् आविर्भूतं च सुष्टयादो प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओं नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वारतात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थिति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं तै प्रत्येति त्वं भूमिरा पो नलो नीलौ नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्म त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भूभुवस्वरं गणादिपूर्वमुच्चार्यं वर्णादि तदनन्तरम् अनुस्वार परतर अर्धेन्दुलसितं तारेण रुद्धम् एतत्त्व मनुष्यरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहितासन्धि शेषा गणेश विद्या गणकरुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणं रदाञ्च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितम् आविर्भूतं च सुष्टयादो प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओं नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वारतात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वो जायते सर्वजगदिदं तत्त्वस्थिति सर्वजगदिदं तैलयमेष्वति सर्वजगदिदं
ऋतम तय प्रत्येति त्वं भूमिरापो नलौ नीलौ नभा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भू भ्रुवस्वरोम गणादि पूर्वमुच्चारम वर्णादि तदनन्तरम अनुस्वार परतर अर्धेन्दुलसितम तारेण रुद्धम एतत्व मनुष्यरूपम गकारो पूर्वरूपम अकारो मध्यरूपम अनुस्वार शांतरूपम बिंदुरूतररूपम नादसंधानम संहिता संधि शेषा गणेश विद्या गणक रुचि निश्चित गायत्री छंदः गणपतिर्देवता ओम गं गणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दंती प्रचोदयात। एकदंतं चतुर्हस्तं पाशमकुशधारिणं रदांच वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगंधानुलिप्तांगं रक्तपुष्पैः पूजितं भक्तानुकंपितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्ट यादव प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वरः। ओम नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोध्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्व जगदिदं तत्त्वो जायते सर्व जगदिदं तत्त्वस्थितति सर्व जगदिदं तैलयमेष्वति सर्व जगदिदं तै प्रत्येति त्वं भूमिरापो नलौ नीलौ नभा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमास्त्वं ब्रह्म भू भ्रुवस्वरोम गणादि पूर्वमुच्चारम वर्णादि तदनन्तरम अनुस्वार परतर अर्धेन्दु इन्दुलसितं तारेण रुद्धम् एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शांतरूपं बिंदुरूतररूपं नादसंधानं संहिता संधि शेषा गणेश विद्या गणक रुचि निश्चित गायत्री छंदः गणपतिर्देवता ओम गं गणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दंती प्रचोदयात। एकदंतं चतुर्हस्तं पाशमकुशधारिणं रदांच वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगंधानुलिप्तांगं रक्तपुष्पैः पूजितं भक्तानुकंपितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्ट यादव प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वरः। ओम नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोध्वार्तात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्व जगदिदं तत्त्वो जायते सर्व जगदिदं तत्त्वस्थितति सर्व जगदिदं तैलयमेष्वति सर्व जगदिदं तै प्रत्येति त्वं भूमिरापो नलौ नीलौ नभा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं स्थायत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो दायन्ति नित्यं त्वं ब्रह्मा
त्वं विष्णु, त्वं रुद्र, त्वं इंद्र, त्वं अग्नि, त्वं वायु, त्वं सूर्य, त्वं चंद्रमास्त्वं ब्रह्म भू पूर्वस्वरों गणादि पूर्वमुच्चारम वर्णादि तदनंतरम अनुस्वार परतर अर्धेन्दुलसितम तारेण रुद्धम एतत्व मनुष्यरूपम गकारो पूर्वरूपम अकारो मध्यरूपम अनुस्वार शांतरूपम बिंदुरूतररूपम नादसंधानम संहिता संधि शेषा गणेश विद्या गणक रुचि निश्चित गायत्री छंदः गणपतिर्देवता ओम गं गणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दंती प्रचोदयात। एकदंतं चतुर्हस्तं पाशमकुशधारिणं रदांच वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगंधानुलिप्तांगं रक्तपुष्पैः पूजितं भक्तानुकंपितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्टयादौ प्रकृते पुरुषात्परः एवं ध्यायति यो नित्यं स योगी योगिना वरः। ओम नमो व्रातपते, नमो गणपते, नमो प्रमथपते, नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वारतात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममय, स्वं चिन्मयः, त्वं आनन्दमय, स्वं ब्रह्ममय, त्वं सच्चिदानन्दादितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वो जायते, सर्वजगदिदं तत्त्वस्थिष्ठति, सर्वजगदिदं तैलयमेष्वति, सर्वजगदिदं तै प्रत्येति। त्वं भूमिरापो नलौ नीलौ नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं स्थायत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्योऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो दायन्ति नित्यं, त्वं ब्रह्मा, त्वं विष्णु, त्वं रुद्र, त्वं इन्द्र, त्वं अग्नि, त्वं वायु, त्वं सूर्य, त्वं चंद्रमास्त्वं ब्रह्म भू पूर्वस्वरों गणादि पूर्वमुच्चारम वर्णादि तदनंतरम अनुस्वार परतर अर्धेन्दुलसितम तारेण रुद्धम एतत्व मनुष्यरूपम गकारो पूर्वरूपम अकारो मध्यरूपम अनुस्वार शांतरूपम बिंदुरूतररूपम नादसंधानम संहिता संधि शेषा गणेश विद्या गणक रुचि निश्चित गायत्री छंदः गणपतिर्देवता ओम गं गणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दंती प्रचोदयात। एकदंतं चतुर्हस्तं पाशमकुशधारिणं रदांच वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगंधानुलिप्तांगं रक्तपुष्पैः पूजितं भक्तानुकंपितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्टयादौ प्रकृते पुरुषात्परः एवं ध्यायति यो नित्यं स योगी योगिना वरः। ओम नमो व्रातपते, नमो गणपते, नमो प्रमथपते, नमस्ते अस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वखल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अवत्वं मां अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवमशिष्यम् अवपश्चातात् अवपुरस्तात् अवउत्तरातात् अवदक्षिणातात् अवचोद्वारतात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाग्ममय, स्वं चिन्मयः, त्वं आनन्दमय, स्वं ब्रह्ममय, त्वं सच्चिदानन्दादितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं तत्त्वो जायते, सर्वजगदिदं तत्त्वस्थिष्ठति, सर्वजगदिदं तैलयमेष्वति, सर्वजगदिदं तै प्रत्येति। त्वं भूमिरा पो नलौ नीलौ नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं स्थायत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्योऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो दायन्ति नित्यं, त्वं ब्रह्मा, त्वं विष्णु, त्वं रुद्र, त्वं इन्द्र, त्वं अग्नि, त्वं वायु, त्वं सूर्य, त्वं चंद्रमास्त्वं ब्रह्म भू पूर्वस्वरों गणादि पूर्वमुच्चारम वर्णादि तदनंतरम अनुस्वार परतर अर्धेन्दुल
विलसितं तारेण रुद्धं एतत्व मनुष्यरूपं गकारो पूर्वरूपं अकारो मध्यरूपं अनुस्वार शान्तरूपं बिन्दुरूतररूपं नादसन्धानं संहिता सन्धि शेषा गणेश विद्या गणक रुचि निश्चित गायत्री छन्दः गणपतिर्देवता ओं गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमकुशधारिणं रदांच वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पितं देवं जगत्कारणमर्चितं आविर्भूतं च सुष्टयादो प्रकृते पुरुषात्पर एवं ध्यायति यो नित्यं स योगी योगिना वर। ओं नमो व्रातपते नमो गणपते नमो प्रमथपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतद् अथर्वशीर्ष योधिते स ब्रह्म भूयाय कल्पते स सर्व विघ्ने बाध्यते स सर्वत सुखमेधते स पंच महापापा प्रमुच्यते सायम धियानो दिवसकृतं पापं नाशयति प्रातर धियानो रात्रिकृतं पापं नाशयति साय प्रातं पयुज्जानो अपापो भवति सर्वात्रा धियानो पविघ्नो भवति धर्मार्थ काम मोक्षं च विन्दति। इदम् अथर्वशीर्षाय न देयं यो यदि मोहा दास्यति स पापीयान भवति सहस्रावर्तनात् यम यम काम ते तम तमनेन साधयते अनेन गणपतिम विंशिंचति स वाग्मी भवति चतुर्थ मनश्च जपति स विद्यावान भवति। इति अथर्व वर्ण वाक्यम ब्रह्माध्यावरणम विधातन विभेति कदाचनेति यो दुर्वा कुरेरजति स वश्य वणोपमो भवति यो लाजेरियजति स यशोवान भवति स मेघावान भवति यो मोदक सहस्त्रेण यजति स वांछित फलम वाप्नोति स साज्य समीर्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्राह्मणान समग्रहयित्वा सूर्य वर्चस्वी भवति सूर्यग्रहे महानदा प्रतिमा सन्निधो वा जत्वा सिद्ध मंत्रो भवति महाविज्ञात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेदम् इत्युपनिषद अथर्ववेदीय गणपति उपनिषद समाप्तम्।